ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सहसीतं न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायन सुयज्ञश्च गौतमो विजयस्तथा अभ्यर्षिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिः ब्राह्मणैः पूर्वं कन्याभिः मन्त्रिभिस्तथा योधैश्च व्याभ्यषिञ्चंस्ते संहृष्टासनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभिस्थितैः चतुर्भिर्लोकपालैश्च सर्वैः देवश्च सङ्गतैः। छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्कासं राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुः वासनेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देव गन्धर्वाः ननृतुश्चापरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूम्यस्य वती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवुराघवोत्सवे सहस्रशतमस्वानां धेनूनां च गवां तथा तदौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30,000,000 ब्राह्मण्येभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः आर्करश्मिप्रतीकासं काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजं दिव्यां प्रायश्चन्मनुजर्षभः वैढूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम् आरजे वाससी दिव्ये सुभन्याभरणानि च आवेक्षमाणा वैदेही प्रददौ वायुसूनवे आवमुच्यात्मनः कण्ठात् हारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञसम्प्रेक्ष्य बभाषे जनकात्मजं प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिः यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय तं हारमसितेक्षणा हन्वांस्तेन हारेण सुशुभे वानरर्षभः।